ॐ हनुमते नमः। ॐ श्रीप्रदाय नमः। ॐ वायुपुत्राय नमः। ॐ रुद्राय नमः। ॐ अनघाय नमः। ॐ अजराय नमः। ॐ अमृत्यवे नमः। ॐ वीरवीराय नमः। ॐ ग्रामवासाय नमः। ॐ जनाश्रयाय नमः। ॐ धनदाय नमः। ॐ निर्गुणाय नमः। ॐ अकायाय नमः। ॐ वीराय नमः। ॐ निधिपतये नमः। ॐ मुनये नमः। ॐ पिङ्गलाक्षाय नमः। ॐ वरदाय नमः। ॐ वाग्मिने नमः। ॐ सीताशोकविनाशनाय नमः। ॐ शिवाय नमः। ॐ सर्वस्मै नमः। ॐ परस्मै नमः। ॐ अव्यक्ताय नमः। ॐ व्यक्ताव्यक्ताय नमः। ॐ रसाधराय नमः। ॐ पिङ्गकेशाय नमः। ॐ पिङ्गरोमणे नमः। ॐ श्रुतिगम्याय नमः। ॐ सनातनाय नमः। ॐ अनादये नमः। ॐ भगवते नमः। ॐ देवाय नमः। ॐ विश्वहेतवे नमः। ॐ निरामयाय नमः। ॐ आरोग्यकर्त्रे नमः। ॐ विश्वेशाय नमः। ॐ विश्वनाथाय नमः। ॐ हरीश्वराय नमः। ॐ भर्गाय नमः। ॐ रामाय नमः। ॐ रामभक्ताय नमः। ॐ कल्याणप्रकर्तये नमः। ॐ स्थिराय नमः। ॐ विश्वम्भराय नमः। ॐ विश्वमूर्तये नमः। ॐ विश्वाकाराय नमः। ॐ विश्वपाय नमः। ॐ विश्वात्मने नमः। ॐ विश्वसेव्याय नमः। ॐ विश्वस्मे नमः। ॐ विश्वहराय नमः। ॐ रवये नमः। ॐ विश्वचेष्टाय नमः। ॐ विश्वगम्याय नमः। ॐ विश्वधेयाय नमः। ॐ कलाधराय नमः। ॐ प्लुङ्गमाय नमः। ॐ कपिश्रेष्ठाय नमः। ॐ ज्येष्ठाय नमः। ॐ वेद्याय नमः। ॐ वनेचराय नमः। ॐ बालाय नमः। ॐ वृद्धाय नमः। ॐ यूने नमः। ॐ तत्त्वाय नमः। ॐ तत्त्वगम्याय नमः। ॐ सखये नमः। ॐ अजाय नमः। ॐ अञ्जनासूनवे नमः। ॐ अव्यग्राय नमः। ॐ ग्रामख्याताय नमः। ॐ धराधराय नमः। ॐ भुरलोकाय नमः। ॐ भुवरलोकाय नमः। ॐ स्वरलोकाय नमः। ॐ महर्लोकाय नमः। ॐ जनलोकाय नमः। ॐ तपोलोकाय नमः। ॐ अव्ययाय नमः। ॐ सत्याय नमः। ॐ ओंकारगम्याय नमः। ॐ प्रणवाय नमः। ॐ व्यापकाय नमः। ॐ अमलाय नमः। ॐ शिवधर्मप्रतिष्ठात्रे नमः। ॐ रामेष्टाय नमः। ॐ फाल्गुनप्रियाय नमः। ॐ गोस्पदीकृतवारीशाय नमः। ॐ पूर्णकामाय नमः। ॐ धरापतये नमः। ॐ रक्षोघ्नाय नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ जानकी प्राणदात्रे नमः। ॐ रक्षः प्राणापहारकाय नमः। ॐ पूर्णाय नमः। ॐ सत्याय नमः। ॐ पीतवाससे नमः। ॐ दिवाकरसमप्रभाय नमः। ॐ देवोद्यानविहारिणे नमः। ॐ देवताभञ्जनाय नमः। ॐ देवताभयभञ्जनाय नमः। ॐ भक्तोदयाय नमः। ॐ भक्तलब्धाय नमः। ॐ भक्तपालनतत्पराय नमः। ॐ द्रोणहर्त्रे नमः। ॐ शक्तिनेत्रे नमः। ॐ शक्तिराक्षसमाकराय नमः। ॐ हनुमते नमः। ॐ श्रीप्रदाय नमः। ॐ वायुपुत्राय नमः। ॐ रुद्राय नमः। ॐ अनघाय नमः। ॐ अजराय नमः। ॐ अमृत्यवे नमः। ॐ वीरवीराय नमः। ॐ ग्रामवासाय नमः। ॐ जनाश्रयाय नमः। ॐ धनदाय नमः। ॐ निर्गुणाय नमः। ॐ अकायाय नमः। ॐ वीराय नमः। ॐ निधिपतये नमः। ॐ मुनये नमः। ॐ पिङ्गलाक्षाय नमः। ॐ ॐ वरदाय नमः। ॐ वाग्मिने नमः। ॐ सीताशोकविनाशनाय नमः। ॐ शिवाय नमः। ॐ सर्वस्मै नमः। ॐ परस्मै नमः। ॐ अव्यक्ताय नमः। ॐ व्यक्ताव्यक्ताय नमः। ॐ रसाधराय नमः। ॐ पिङ्गकेशाय नमः। ॐ पिङ्गरोमणे नमः। ॐ श्रुतिगम्याय नमः। ॐ सनातनाय नमः। ॐ अनादये नमः। ॐ भगवते नमः। ॐ देवाय नमः। ॐ विश्वहेतवे नमः। ॐ निरामयाय नमः। ॐ आरोग्यकर्त्रे नमः। ॐ विश्वेशाय नमः। ॐ विश्वनाथाय नमः। ॐ हरीश्वराय नमः। ॐ भर्गाय नमः। ॐ रामाय नमः। ॐ रामभक्ताय नमः। ॐ कल्याणप्रकर्तये नमः। ॐ स्थिराय नमः। ॐ विश्वम्भराय नमः। ॐ विश्वमूर्तये नमः। ॐ विश्वाकाराय नमः। ॐ विश्वपाय नमः। ॐ विश्वात्मने नमः। ॐ विश्वसेव्याय नमः। ॐ विश्वस्मै नमः। ॐ विश्वहराय नमः। ॐ रवये नमः। ॐ विश्वचेष्टाय नमः। ॐ विश्वगम्याय नमः। ॐ विश्वधेयाय नमः। ॐ कलाधराय नमः। ॐ प्लुङ्गमाय नमः। ॐ कपिश्रेष्ठाय नमः। ॐ ज्येष्ठाय नमः। ॐ वेद्याय नमः। ॐ वनेचराय नमः। ॐ बालाय नमः। ॐ वृद्धाय नमः। ॐ यूने नमः। ॐ तत्त्वाय नमः। ॐ तत्त्वगम्याय नमः। ॐ सखये नमः। ॐ अजाय नमः। ॐ अञ्जनासूनवे नमः। ॐ अव्यग्राय नमः। ॐ ग्रामख्याताय नमः। ॐ धराधराय नमः। ॐ भुरलोकाय नमः। ॐ भुवरलोकाय नमः। ॐ स्वरलोकाय नमः। ॐ महर्लोकाय नमः। ॐ जनलोकाय नमः। ॐ तपोलोकाय नमः। ॐ अव्ययाय नमः। ॐ सत्याय नमः। ॐ ओंकारगम्याय नमः। ॐ प्रणवाय नमः। ॐ व्यापकाय नमः। ॐ अमलाय नमः। ॐ शिवधर्मप्रतिष्ठात्रे नमः। ॐ रामेष्टाय नमः। ॐ फाल्गुनप्रियाय नमः। ॐ गोस्पदीकृतवारीशाय नमः। ॐ पूर्णकामाय नमः। ॐ धरापतये नमः। ॐ रक्षोघ्नाय नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ जानकी प्राणदात्रे नमः। ॐ रक्षः प्राणापहारकाय नमः। ॐ पूर्णाय नमः। ॐ सत्याय नमः। ॐ पीतवाससे नमः। ॐ दिवाकरसमप्रभाय नमः। ॐ देवोद्यानविहारिणे नमः। ॐ देवताभञ्जनाय नमः। ॐ देवताभयभञ्जनाय नमः। ॐ भक्तोदयाय नमः। ॐ भक्तलब्धाय नमः। ॐ भक्तपालनतत्पराय नमः। ॐ द्रोणहर्त्रे नमः। ॐ शक्तिनेत्रे नमः। ॐ शक्तिराक्षसमाकराय नमः। ॐ हनुमते नमः। ॐ श्रीप्रदाय नमः। ॐ वायुपुत्राय नमः। ॐ रुद्राय नमः। ॐ अनघाय नमः। ॐ अजराय नमः। ॐ अमृत्यवे नमः। ॐ वीरवीराय नमः। ॐ ग्रामवासाय नमः। ॐ जनाश्रयाय नमः। ॐ धनदाय नमः। ॐ निर्गुणाय नमः। ॐ अकायाय नमः। ॐ वीराय नमः। ॐ निधिपतये नमः। ॐ मुनये नमः। ॐ पिङ्गलाक्षाय नमः। ॐ वरदाय नमः। ॐ वाग्मिने नमः। ॐ सीताशोकविनाशनाय नमः। ॐ शिवाय नमः। ॐ सर्वस्मै नमः। ॐ परस्मै नमः। ॐ अव्यक्ताय नमः। ॐ व्यक्ताव्यक्ताय नमः। ॐ रसाधराय नमः। ॐ पिङ्गकेशाय नमः। ॐ पिङ्गरोमणे नमः। ॐ श्रुतिगम्याय नमः। ॐ सनातनाय नमः। ॐ अनादये नमः। ॐ भगवते नमः। ॐ देवाय नमः। ॐ विश्वहेतवे नमः। ॐ निरामयाय नमः। ॐ आरोग्यकर्त्रे नमः। ॐ विश्वेशाय नमः। ॐ विश्वनाथाय नमः। ॐ हरीश्वराय नमः। ॐ भर्गाय नमः। ॐ रामाय नमः। ॐ रामभक्ताय नमः। ॐ कल्याणप्रकर्तये नमः। ॐ स्थिराय नमः। ॐ विश्वम्भराय नमः। ॐ विश्वमूर्तये नमः। ॐ विश्वाकाराय नमः। ॐ विश्वपाय नमः। ॐ विश्वात्मने नमः। ॐ विश्वसेव्याय नमः। ॐ विश्वस्मे नमः। ॐ विश्वहराय नमः। ॐ रवये नमः। ॐ विश्वचेष्टाय नमः। ॐ विश्वगम्याय नमः। ॐ विश्वधेयाय नमः। ॐ कलाधराय नमः। ॐ प्लङ्गमाय नमः। ॐ कपिश्रेष्ठाय नमः। ॐ ज्येष्ठाय नमः। ॐ वेद्याय नमः। ॐ वनेचराय नमः। ॐ बालाय नमः। ॐ वृद्धाय नमः। ॐ यूने नमः। ॐ तत्त्वाय नमः। ॐ तत्त्वगम्याय नमः। ॐ सखये नमः। ॐ अजाय नमः। ॐ अञ्जनासूनवे नमः। ॐ अव्यग्राय नमः। ॐ ग्रामख्याताय नमः। ॐ धराधराय नमः। ॐ भूर्लोकाय नमः। ॐ भुवरलोकाय नमः। ॐ स्वरलोकाय नमः। ॐ महर्लोकाय नमः। ॐ जनलोकाय नमः। ॐ तपोलोकाय नमः। ॐ अव्ययाय नमः। ॐ सत्याय नमः। ॐ ओंकारगम्याय नमः। ॐ प्रणवाय नमः। ॐ व्यापकाय नमः। ॐ अमलाय नमः। ॐ शिवधर्मप्रतिष्ठात्रे नमः। ॐ रामेष्टाय नमः। ॐ फाल्गुनप्रियाय नमः। ॐ गोस्पदीकृतवारीशाय नमः। ॐ पूर्णकामाय नमः। ॐ धरापतये नमः। ॐ रक्षोघ्नाय नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ जानकी प्राणदात्रे नमः। ॐ रक्षः प्राणापहारकाय नमः। ॐ पूर्णाय नमः। ॐ सत्याय नमः। ॐ पीतवाससे नमः। ॐ दिवाकरसमप्रभाय नमः। ॐ देवोद्यानविहारिणे नमः। ॐ देवताभञ्जनाय नमः। ॐ देवताभयभञ्जनाय नमः। ॐ भक्तोदयाय नमः। ॐ भक्तलब्धाय नमः। ॐ भक्तपालनतत्पराय नमः। ॐ द्रोणहर्त्रे नमः। ॐ शक्तिनेत्रे नमः। ॐ शक्तिराक्षसमाकराय नमः। ॐ हनुमते नमः। ॐ श्रीप्रदाय नमः। ॐ वायुपुत्राय नमः। ॐ रुद्राय नमः। ॐ अनघाय नमः। ॐ अजराय नमः। ॐ अमृत्यवे नमः। ॐ वीरवीराय नमः। ॐ ग्रामवासाय नमः। ॐ जनाश्रयाय नमः। ॐ धनदाय नमः। ॐ निर्गुणाय नमः। ॐ अकायाय नमः। ॐ वीराय नमः। ॐ निधिपतये नमः। ॐ मुनये नमः। ॐ पिङ्गलाक्षाय नमः। ॐ वरदाय नमः। ॐ वाग्मिने नमः। ॐ सीताशोकविनाशनाय नमः। ॐ शिवाय नमः। ॐ सर्वस्मै नमः। ॐ परस्मै नमः। ॐ अव्यक्ताय नमः। ॐ व्यक्ताव्यक्ताय नमः। ॐ रसाधराय नमः। ॐ पिङ्गकेशाय नमः। ॐ पिङ्गरोमणे नमः। ॐ श्रुतिगम्याय नमः। ॐ सनातनाय नमः। ॐ अनादये नमः। ॐ भगवते नमः। ॐ देवाय नमः। ॐ विश्वहेतवे नमः। ॐ निरामयाय नमः। ॐ आरोग्यकर्त्रे नमः। ॐ विश्वेशाय नमः। ॐ विश्वनाथाय नमः। ॐ हरीश्वराय नमः। ॐ भर्गाय नमः। ॐ रामाय नमः। ॐ रामभक्ताय नमः। ॐ कल्याणप्रकर्तये नमः। ॐ स्थिराय नमः। ॐ विश्वम्भराय नमः। ॐ विश्वमूर्तये नमः। ॐ विश्वाकाराय नमः। ॐ विश्वपाय नमः। ॐ विश्वात्मने नमः। ॐ विश्वसेव्याय नमः। ॐ विश्वस्मे नमः। ॐ विश्वहराय नमः। ॐ रवये नमः। ॐ विश्वचेष्टाय नमः। ॐ विश्वगम्याय नमः। ॐ विश्वधेयाय नमः। ॐ कलाधराय नमः। ॐ प्लङ्गमाय नमः। ॐ कपिश्रेष्ठाय नमः। ॐ ज्येष्ठाय नमः। ॐ वेद्याय नमः। ॐ वनेचराय नमः। ॐ बालाय नमः। ॐ वृद्धाय नमः। ॐ यूने नमः। ॐ तत्त्वाय नमः। ॐ तत्त्वगम्याय नमः। ॐ सखये नमः। ॐ अजाय नमः। ॐ अञ्जनासूनवे नमः। ॐ अव्यग्राय नमः। ॐ ग्रामख्याताय नमः। ॐ धराधराय नमः। ॐ भूर्लोकाय नमः। ॐ भुवरलोकाय नमः। ॐ स्वरलोकाय नमः। ॐ महर्लोकाय नमः। ॐ जनलोकाय नमः। ॐ तपोलोकाय नमः। ॐ अव्ययाय नमः। ॐ सत्याय नमः। ॐ ओंकारगम्याय नमः। ॐ प्रणवाय नमः। ॐ व्यापकाय नमः। ॐ अमलाय नमः। ॐ शिवधर्मप्रतिष्ठात्रे नमः। ॐ रामेष्टाय नमः। ॐ फाल्गुनप्रियाय नमः। ॐ गोस्पदीकृतवारीशाय नमः। ॐ पूर्णकामाय नमः। ॐ धरापतये नमः। ॐ रक्षोघ्नाय नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ जानकी प्राणदात्रे नमः। ॐ रक्षः प्राणापहारकाय नमः। ॐ पूर्णाय नमः। ॐ सत्याय नमः। ॐ पीतवाससे नमः। ॐ दिवाकरसमप्रभाय नमः। ॐ देवोद्यानविहारिणे नमः। ॐ देवताभञ्जनाय नमः। ॐ देवताभयभञ्जनाय नमः। ॐ भक्तोदयाय नमः। ॐ भक्तलब्धाय नमः। ॐ भक्तपालनतत्पराय नमः। ॐ द्रोणहर्त्रे नमः। ॐ शक्तिनेत्रे नमः। ॐ शक्तिराक्षसमाकराय नमः। ॐ हनुमते नमः। ॐ श्रीप्रदाय नमः। ॐ वायुपुत्राय नमः। ॐ रुद्राय नमः। ॐ अनघाय नमः। ॐ अजराय नमः। ॐ अमृत्यवे नमः। ॐ वीरवीराय नमः। ॐ ग्रामवासाय नमः। ॐ जनाश्रयाय नमः। ॐ धनदाय नमः। ॐ निर्गुणाय नमः। ॐ अकायाय नमः। ॐ वीराय नमः। ॐ निधिपतये नमः। ॐ मुनये नमः। ॐ पिङ्गलाक्षाय नमः। ॐ वरदाय नमः। ॐ वाग्मिने नमः। ॐ सीताशोकविनाशनाय नमः। ॐ शिवाय नमः। ॐ सर्वस्मै नमः। ॐ परस्मै नमः। ॐ अव्यक्ताय नमः। ॐ व्यक्ताव्यक्ताय नमः। ॐ रसाधराय नमः। ॐ पिङ्गकेशाय नमः। ॐ पिङ्गरोमणे नमः। ॐ श्रुतिगम्याय नमः। ॐ सनातनाय नमः। ॐ अनादये नमः। ॐ भगवते नमः। ॐ देवाय नमः। ॐ विश्वहेतवे नमः। ॐ निरामयाय नमः। ॐ आरोग्यकर्त्रे नमः। ॐ विश्वेशाय नमः। ॐ विश्वनाथाय नमः। ॐ हरीश्वराय नमः। ॐ भर्गाय नमः। ॐ रामाय नमः। ॐ रामभक्ताय नमः। ॐ कल्याणप्रकर्तये नमः। ॐ स्थिराय नमः। ॐ विश्वम्भराय नमः। ॐ विश्वमूर्तये नमः। ॐ विश्वाकाराय नमः। ॐ विश्वपाय नमः। ॐ विश्वात्मने नमः। ॐ विश्वसेव्याय नमः। ॐ विश्वस्मे नमः। ॐ विश्वहराय नमः। ॐ रवये नमः। ॐ विश्वचेष्टाय नमः। ॐ विश्वगम्याय नमः। ॐ विश्वधेयाय नमः। ॐ कलाधराय नमः। ॐ प्लङ्गमाय नमः। ॐ कपिश्रेष्ठाय नमः। ॐ ज्येष्ठाय नमः। ॐ वेद्याय नमः। ॐ वनेचराय नमः। ॐ बालाय नमः। ॐ वृद्धाय नमः। ॐ यूने नमः। ॐ तत्त्वाय नमः। ॐ तत्त्वगम्याय नमः। ॐ सखये नमः। ॐ अजाय नमः। ॐ अञ्जनासूनवे नमः। ॐ अव्यग्राय नमः। ॐ ग्रामख्याताय नमः। ॐ धराधराय नमः। ॐ भूर्लोकाय नमः। ॐ भुवर्लोकाय नमः। ॐ स्वरलोकाय नमः। ॐ महर्लोकाय नमः। ॐ जनलोकाय नमः। ॐ तपोलोकाय नमः। ॐ अव्ययाय नमः। ॐ सत्याय नमः। ॐ ओंकारगम्याय नमः। ॐ प्रणवाय नमः। ॐ व्यापकाय नमः। ॐ अमलाय नमः। ॐ शिवधर्मप्रतिष्ठात्रे नमः। ॐ रामेष्टाय नमः। ॐ फाल्गुनप्रियाय नमः।